अथैकोनविंशः सर्गः। स वानरमहाराजः शयानः शरपीडितः प्रत्युक्तो हेतुमद्वाक्यैर्नोत्तरम् प्रत्यपद्यत। अश्मभिः परिभिन्नाङ्गः पादपैराहतो भृशम् रामबाणेन चाक्रान्तो जीवितान्ते मुमोहसः। तम् भार्या बाणमोक्षेण रामदत्तेन संयुगे हतम् प्लवगशार्दूलम् ताराशुश्राववालिनम्। सा स पुत्रा प्रियम् श्रुत्वा वधम् भर्तुः सुदारुणम् निष्पपातभृशम् तस्मादुद्विग्ना गिरिकन्दरात्। ये त्वम् गदपरीवारा वानराहि महाबलाः ते सकार्मुकमालोक्य रामम् त्रस्ताः प्रदुद्रुवुः। सा ददर्श ततस्त्रस्तान् हरीनापततो द्रुतम् यूथादेव परिभ्रष्टान् मृगान् निहतयूथपान्। तानुवाच समासाद्य दुःखितान् दुःखिता सती रामवित्रासितान् सर्वाननुबद्धानिवेशुभिः। वानरा राजसिंहस्य यस्य यूयम् पुरःसराः तम् विहाय सुवित्रस्ताः कस्माद्रवत दुर्गतः। राज्यहेतोः स चेद्भ्राता भ्रात्रा क्रूरेण पातितः रामेण प्रहितैर्दूरान्मार्गणैर्दूरपातिभिः। कपिपत्न्या वचः श्रुत्वा कपयः कामरूपिणः प्राप्तकालमविश्लिष्टमूचुर्वचनमङ्गना। जीवपुत्रे निवर्तस्व पुत्रम् रक्षस्व चाङ्गदम् अन्तको रामरूपेण हत्वा नयति वालिनम्। क्षिप्तान् वृक्षान् समाविध्य विपुलाश्च तथा शिलाः वाली वज्रसमैर्बाणैर्वज्रेणेव निपातितः। अभिभूतमिदम् सर्वम् विद्रुतम् वानरम् बलम् अस्मिन् प्लवगशार्दूले हते शक्रसमप्रभे। रक्ष्यताम् नगरी शूरैरङ्गदश्चाभिषिच्यताम् पदस्थम् वालिनः पुत्रम् भजिष्यन्ति प्लवङ्गमाः। अथवा रुचितम् स्थानमिहते रुचिरानने आविशन्ति च दुर्गाणि क्षिप्रमद्यैव वानराः। अभार्याः सह भार्याश्च सन्त्यत्र वनचारिणः लुब्धेभ्यो विप्रलब्धेभ्यस्तेभ्यो नः सुमहद्भयम्। अल्पान्तरगतानाम् तु श्रुत्वा वचनमङ्गना आत्मनः प्रतिरूपम् सा बभाषे चारुहासिनी। पुत्रेण मम किम् कार्यम् राज्येनापि किमात्मना कपिसिंहे महाभागे तस्मिन् भर्तरि नश्यति। पादमूलम् गमिष्यामि तस्यैवाहम् महात्मनः योऽसौ रामप्रयुक्तेन शरेण विनिपातितः। एवमुक्त्वा प्रदुद्राव रुदती शोकमूर्च्छिता शिरश्चोरश्च बाहुभ्याम् दुःखेन समभिघ्नति। सा व्रजन्ती ददर्शाथ पतिम् निपतितम् भुवि हन्तारम् वानरेन्द्राणाम् समरेष्वनिवर्तिनाम्। क्षेप्तारम् पर्वतेन्द्राणाम् वज्राणामिव वासवम् महावातसमाविष्टम् महामेघौघनिस्वनम् शक्रतुल्यपराक्रान्तम् वृष्ट्वेवोपरतम् घनम् नर्दन्तम् नर्दताम् भीमम् शूरम् शूरेण पातितम्। शार्दूलेनामिषस्यार्थे मृगराजमिवाहतम् अर्चितम् सर्वलोकस्य सपताकम् सवेदिकम्। नागहेतोः सुपर्णेन चैत्यमुन्मथितम् यथा अवष्टभ्यावतिष्ठन्तम् ददर्श धनुरूर्जितम्। रामम् रामानुजम् चैव भर्तुश्चैव तथानुजम् तानतीत्य समासाद्य भर्तारम् निहतम् रणे। समीक्ष्य व्यथिता भूमौ सम्भ्रान्ता निपपातः सुप्तेव पुनरुत्थाय आर्यपुत्रेति वादिनी। रुरोदसापतिम् दृष्ट्वा संवीतम् मृत्युदामभिः तामवेक्ष्य तु सुग्रीवः क्रोशन्तीम् कुररीमिव। विषादमगमत्कष्टम् दृष्ट्वा चाङ्गदमागतम्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 19 सर्गः।